अत द्वितीयाष्टक पंचम प्रश्न प्रारंभ प्राणो रक्षति विश्वमेजत् यर्यो भूत्वा बहुधा बहूनि स यत्सर्वं व्यानशे यो देवो देवेषु विभोरन्तः आवृदूतात् क्षेत्रियध्वरद्वृषा तमित्प्राणं मनसोपशिक्षत अग्रं देवानामिदमत्वनो हविः मनसश्चित्तेदम् भूतं भव्यं च गुप्यते तद्धि देवेष्वग्रियम् आनयेतु पुरश्चरम् सह देवैरिमगुम्भवम् मनःश्रेयसि श्रेयसि कर्मणि यज्ञपतिम् दधत् युषताम् मे वागिदगुम् हविः विराड्देवी पुरोहिता अव्यवाडनपायिनी यजारूपाणि बहुधा वदन्ति एषागुंसि देवाः परमे जनित्रे सा नो विराडनपस्फुरन्ति वाग्देवी दुषतामिदगुम् हविः चक्षुर्देवानाम् ज्योतिरमृते न्यक्तम् अस्य विज्ञानाय बहुधा निधीयते तस्य सुम्नमशीमहि मानोहासेद्विचक्षणम् आयुरिन्नः प्रदीर्यताम् अनन्धाश्चक्षुषा वयम् जीवा ज्योतिरशीमहि सुभर्ज्योतिरुतामृतम् श्रोत्रेण भद्रमुत शृण्वन्ति सत्यम् श्रोत्रेण वाचम् बहुधोद्यमानाम् श्रोत्रेण मोदश्च महश्च श्रूयते श्रोत्रेण सर्वा दिश आशृणोमि येन प्राच्या उत दक्षिणा प्रतीच्ये दिश शृण्वन्त्युत्तरात् तदिच्छ्रोत्रम् बहुधोद्यमानम् अरान्न नेमिः परिसर्वम् बभूव उदेहि वा जन्यो अस्य प्स्वन्तः इदगुम् राष्ट्रमाविशसो नृतावत् यो रोहितो विश्वमिदम् जजान स नो राष्ट्रेषु सुधिताम् दधातु रोहगुम् रोहगुम् रोहित आरोह प्रजाभिर्वृद्धिम् जनुषामुपस्थम् ताभिः सगुम् रब्धो अविदक्षणुर्वीः दातुम् प्रपश्यन्निह राष्ट्रमाहाः आहारिषेद्राष्ट्रमिह रोहितः मृधो व्यास्थदभयम् नो अस्तु अस्मभ्यम् या वा पृथिवी शक्वरीभिः राष्ट्रम् दुहाथामिह रेवतीभिः विममर्शरोहितो विश्वरूपः समाचक्राणः प्ररुहो रुहश्च दिवम् गत्वा यमहता महिम्ना विनो राष्ट्रमुनत्तुपयसा स्वेन यास्ते विशस्तपसा सम्बभूवुः गायत्रम् वत्समनुतास्त आगुः तास्ताविशन्तु महसा स्वेन सम्माता पुत्रो अभ्येतु रोहितः यूयमुग्रामरुतः पृश्निमातरः इन्द्रेण सयुजा प्रमृणेथ शत्रून् आवोरोहितो अशृणोदभिद्यवः त्रिसप्तासो मरुतः स्वादुसम्मुदः रोहितोद्यावा पृथिवी जान तस्मिग्स्तन्तम् परमेष्ठीततान तस्मिञ्छिश्रिये अज एकपात् अदृगिम् हद्या वा पृथिवी बलेन रोहितोद्या वा पृथिवी अदृगम्हत् तेन सुवस्तभितम् तेन नाकः सो अन्तरिक्षे रजसोऽभिमानः तेन देवाः सुभरन् रविन्दन् सुषेवन् पाभानवो देदिवागुंसम् समग्रासो जुह्वो जातवेदः उक्षन्ति त्वा वाजिनमाधृतेन सगुंसमग्ने युवसे भोजनानि अग्ने शर्धमहते सौभगाय तवद्युम्नान्यत्तमानि सन्तो सञ्जास्पत्यगुंसिजममाकृणुष्व शत्रोजतामभितिष्ठामहागुंसि पुनर्नविन्द्रो मघवा ददातु धनानि शक्रोधन्यः सुराधाः अर्वाचीनम् कृणुताम् याचितो मनः शुष्केनो अस्य हविषो जुषाणः यानि नो दिनम् धनानि जहर्थशूरमन्युना इन्द्रानुविन्दनस्तानि अनेन हविषा पुनः इन्द्र आशाभ्यः परि सर्वाभ्योऽभयङ्करत्
जेताशत्रोन् विचर्षणिः आकोत्यैत्वा कामागत्वा समृधे त्वा पुरोदधे अमृतत्वाय जीवसे आकूतिमस्यावसे काममस्य समृद्ध्यै इन्द्रस्य निन्दते धिगः आकूतिम् देवीम् मनसः पुरोदधे यज्ञस्य माता सुहवा मे अस्तु यदिच्छामि मनसा सकामः विदेयमेन हृदये निविष्टम् सेदग्निरग्निगुम्रत्येत्यन्यान् यत्र वाजीतनयो वीडुपाणिः सहस्रपाथा अक्षरा समेति पाशानाम् त्वाशापालेभ्यः चतुर्भ्यो अमृतेभ्यः इदम् भूतस्याध्यक्षेभ्यः विधेमहविषाभयम् विश्वा आशा मधुना सगम् सृजामि अनमेव आप ओषधयो भवन्तो अयम् यजमानो मृधो व्यस्यताम् अगृभीताः पशवः सन्तु सर्वे अग्निः सोमो वरुणो मित्र इन्द्रः बृहस्पतिः सविता यः सहस्री ऊषानो गोभिरवसा सरस्वती त्वष्टारूपाणि समनक्तु यज्ञैः त्वष्टारूपाणि दधति सरस्वती ओषाभगगुम् सविता नो ददातु बृहस्पतिर्दददिन्द्रः सहस्रम् मित्रो दाता वरुणः सोमो अग्निः आनोभरभगमिन्द्रद्युमन्तम् निते देष्णस्य धीमहि प्ररेगे उर्व इव पप्रथे कामो अस्मे तमापृणा वसुपते वसूनाम् इमम् कामम् मन्दजागोभिरश्वैः चन्द्रवताराधसा पप्रथश्च सुवर्यवो मतिभिस्तुभ्यम् विप्राः इन्द्राय वाहः कुशिकासो अक्रन् इन्द्रस्य नु वीर्याणि प्रवोचम् यानि चकार प्रथमानि वज्री अहन्न हिमन्वपस्तकर्द प्रवक्षणा अभिनः पर्वतानाम् अहन्नहिम् पर्वते शिश्रियाणम् त्वष्टास्मै वज्रग्रस्वर्यम् ततक्ष आश्रादिवधेन वस्यन्दमानाः अञ्जः समुद्रमवजग्मुरापः वृषायमानो वृणीत सोमम् त्रिकद्रुकेष्वपि वत्सितस्य आसायकम् मघवा दत्तवज्रम् अहन्नेनम् प्रथमजामहीनाम् यदिन्द्राहम् प्रथमजामहीनाम् आन्मायिनामविनाः प्रोतमायाः आत्सूर्यम् जनयन्द्यामुषासम् आदेक्नाशत्रोन्न किला विवित्से अहम् वृत्रम् वृत्ततरम् व्यगुंसम् इन्द्रो वज्रेण महता वधेन स्कन्धागुंसी वकुलिशेनाविकृक्ना अहिशयत उपपृपृथिव्याम् अयोध्येव दुर्मद आहिजुह्वे महावीरम् तु विबाधमृजीषम् नातारेरस्य समृतिम् बधानाम् सर्वम् रुचानाः पिपिष इन्द्रशत्रुः विश्वो विहाया अरतिः वसुर्दधे हस्ते दक्षिणे परनिर्नशिश्रथत् श्रवस्य या नशिश्रथत् विश्वस्मा इति शुध्यसे देवत्रा हव्यमोहिषे विश्वस्मा इत्सुकृते वारमृण्वति अग्निर्द्वाराव्यृण्वति उदुज्जिहानो अभिकाममीरयन् प्रपञ्चन् विश्वाभुवनानि पूर्वथा आकेतुनाशुषमिद्धो यविष्ठः कामन्नो अग्ने अभिहर्य दिग्भ्यः जुषाणो हव्यममृतेषु धूढ्यः आनो रयिम् बहुलाङ्गोमतीमिषम् विधेहि यक्षदमृतेषु भूषन् अश्विना यज्ञमागतम् दाशुषः पुरुदगुंससा कोषा रक्षतु नो रयिम् इमम् यज्ञमश्विना वर्धयन्ता इमौ रयिम् यजमानाय धत्तम् इमौ पशून् रक्षताम् विश्वतो नः कोषा नः पातु सदमप्रयुच्छन् प्रते महे सरस्वति सुभगे वाजिनीवति सत्यवाचे भरे मतिम् इदन्ते हव्यम् घृतवत् सरस्वति सत्यवाचे प्रभरे मा हवीगुंषि इमानि ते दुरितासौ भगानि तेभिर्वयगुम् सुभगा सस्याम
यज्ञो राजो यज्ञीशे वसूनाम् यज्ञसस्यानामुत सुक्षितीनाम् यज्ञ इष्टः पूर्वचित्तिम् दधातु यज्ञो ब्रह्मन् वागुम् अप्येतु देवान् अयम् यज्ञो वर्धताङ्गोभिरश्वैः इयम् वेदिस्वपत्या सुवीरा इदम् बर्हिरति बर्हि गृष्यन्या इमम् यज्ञम् विश्वे अवन्तु देवाः भग एव भगवागुम्मस्तु देवाः तेन वयम् भगवन्तः स्याम तन्त्वा भग सर्वयुज्यो हवेमे स नो भगपुर एता भवेह भग प्रणेतर्भग सत्यराधः भगे मान्धियमुद वददन्नः भग प्रणोजनयगोभिरश्वैः भग प्रणर्भिर्नृवन्तः स्याम शश्वतेः समा उपयन्ति लोकाः शश्वतेः समा उपयन्त्यापः इष्टम् पोर्तकम् शश्वतेनागुम् समानागुम् शाश्वतेन अविशेष्टानन्तम् लोकम् परमारुरोह इयमेव साया प्रथमा व्यौच्छत् सा रूपाणि कुरुते पञ्च देवी द्वे स्वसारोपयतस्तन्त्रमेतत् सनातनम् विततकुम् षण्मयूखम् अवान्यागस्तन्तोऽन्तिरतो धत्तो अन्यान् नावपृज्याते न गमाते अन्तम् आवोयन्तूदवाहासो अद्य वृष्टिङ्गे विश्वे मरुतो जनन्ति अयञ्जो अग्निर्मरुतः समिद्धः एतञ्जुषध्वम् कवयो युवानः धारावरा मरुतो धिष्णुवोजसः मृगान भीमास्तविषेभिरूर्मिभिः अग्नयो न शुशुचानारुजीषिणः भ्रुमिन्धमन्त उपगा अवृण्वत विचक्रमेत्रिर्देवः आवेधसन्निलपृष्ठम् बृहन्तम् बृहस्पतिकुम् सदने सादयध्वम् सादद्यो निन्दम आदिदिवागुंसम् हिरण्यवर्णमरुषगुंसपेम स हि शुचिः शतपत्रः स शुन्ध्योः हिरण्यवाशीर्षिरः सुवर्षाः बृहस्पतिः सस्वावेश विश्वाः ओरो सखिर्भ्य आसतिम् करिष्ठः ओषग्भ्यस्तव व्रते वयम् करिष्येम कदाचन स्तोतारस्त इहस्मसि यास्ते पोषन्नावो अन्तः समुद्रे हिरण्ययीरन्तरिक्षे चरन्ति याभिर्यासि धोत्यागुंसौर्यस्य कामेन कृतश्रव इच्छमानः अरण्यान्यरण्यान्यसौ या प्रेवनश्यसि कथा ग्रामन्न पृच्छसि न त्वाभिरिव विन्दति वृषाराय वदते यदुपावति चिच्चिकः आघाटीभिरिव धावयन् अरण्या निर्महीयते उत गाव इवादन् उतो वेश्मेव दृश्यते उतो अरण्यानि सायम् शकटेरिव सर्जति कामङ्गैष आह्वयति दार्वङ्गैष उपावधीत् वसन्नरण्यान्यागम् सायम् अकृक्ष इति मन्यते न वा अरण्यानिर्हन्ति अन्यश्चेन्नाभिगच्छति स्वादोः फलस्य जग्ध्वा यत्र कामम् निपद्यते आञ्जनगन्धीगुंसुरधीम् बह्वन्नाम कृषेवलाम् प्राहम् मृगाणाम् मातरम् अरण्यानेमशगुंसिषम् वार्त्रहत्याय शवसे कृतनासाह्याय च इन्द्रत्वावर्तयामसि सुब्रह्माणम् वीरवन्तम् बृहन्तम् उरुङ्गभीरम् पृथुबुद्धमिन्द्र श्रुतर्षिमुग्रमभिमातिशाहम् अस्मभ्यम् चित्रम् वृषणगुम् रयिन्दाः क्षेत्रिजयित्वा निररत्ययित्वा गृहोमुञ्चामि वरुणस्य पाशात् अनागसम् ब्रह्मणे त्वा करोमि शिवे ते द्यावा पृथिवी उभे इमे शन्ते अग्निः सहाद्भिरस्तु शञ्जावा पृथिवी सहौषधीभिः शमन्तरिक्षगम् सह वातेन ते शन्ते चतस्रः प्रदिशो भवन्तो या देवेश्चतस्रः प्रदिशः वातपत्नीरभिसौर्यो विचष्टे तासाहान्त्वा जरस आदधामि
प्रयक्ष्मेतु निरृतिम् पराचैः अमोचयक्ष्माद्दुरितादवर्त्यै दृढः पाशान्निरृत्यै चोदमोचि अहावर्त्यमविदत्स्योनम् अप्यभोद्भद्रे सुकृतस्य लोके सोऽर्यमृतम् तमसोग्राह्यायत् देवा अमुञ्चन्नसृजन्येन सह एवमहमिमम् क्षेत्रिराज्यामि शपुंसात् द्रुहो मुञ्चामि वरुणस्य पाशात् बृहस्पते युवमिन्द्रश्च वस्वः दिव्यस्येषाथे उत पार्थिवस्य भक्तगुम् रयज्ञस्तु मते कीरयेचित् यूयम् पातः स्वस्तिभिः सदा नः देवायुधमिन्द्रमाजोहुमानाः विश्वावृधमभिये रक्षमाणाः येन हता दीर्घमध्वानमायन् अनन्तमर्थमनिवर्त्स्यमानाः यत्ते सुजाते हिमवत्सु भेषजम् मयोभूः शन्तमायद्धृतोऽसि ततो नो देहि सीबले अदो गिरिभ्यो अधियत्प्रधावसि सगुंशोभमाना कन्येव शुभ्रे तान् त्वामुद्गला हविषावर्धयन्ति सा नः सीबले रयिमाभाजदेह पूर्वम् देवा अपरेणानुपश्यन् जन्मभिः जन्मान्यवरेः पराणि वेदानि देवा अयमस्मीति माम् अहगुम् हित्वा शरीरम् जरसः परस्तात् प्राणापानौ चक्षुश्रोत्रम् वाचम् मनसि सम्भृताम् हित्वा शरीरम् जरसः परस्तात् आभूतिम् भूतिम् वयमश्नवामहे इमा एव ता उषसो या प्रथमा व्यौच्छन्द ता देव्यः कुर्वते पञ्चरूपा शश्वतीर्नावपृज्यन्ति न गमन्त्यन्तम् वसूनान्ताधीतेन रुद्राणामोर्म्या आदित्यानाम् तेजसा विश्वेषाम् देवानाम् क्रतुना मरुतामेम्ना जुहोमि स्वाहा अभिभूतिरहमागमम् इन्द्रसखा स्वायुधः आश्वासासु दुःशहः इदम् वर्चो अग्निना दत्तमागात् यशो भर्गः सह ओजो बलम् च दीर्घायुत्वाय शतशारदाय प्रतिगृह्णामि महते वीर्याय आयुरसि विश्वायुरसि सर्वायुरसि सर्वमायुरसि सर्वम् आयुर्भूयात् सर्वमायुर्गेषम् भूर्भुवः सुवः अग्निर्धर्मेणान्नादः मृत्युर्धर्मेणान्नपतिः ब्रह्मक्षत्रज्ञः स्वाहा प्रजापतिः प्रणेता बृहस्पतिः पुनरेता यमः पन्थाः चन्द्रमाः पुनरसुः स्वाहा अग्निरन्नादोन्नपतिः अन्नाद्यमस्मिन् यज्ञे यजमानाय ददातु स्वाहा सोमो राजा राजपतिः राज्यमस्मिन् यज्ञे यजमानाय ददातु स्वाहा वरुणः सम्राट् सम्राट्पतिः साम्राज्यमस्मिन् यज्ञे यजमानाय ददातु स्वाहा मित्रः क्षत्रम् क्षत्रपतिः क्षत्रमस्मिन् यज्ञे यजमानाय ददातु स्वाहा इन्द्रो बलम् बलपतिः बलमस्मिन् यज्ञे यजमानाय ददातु स्वाहा बृहस्पतिर्ब्रह्म ब्रह्मपतिः ब्रह्मास्मिन् यज्ञे यजमानाय ददातु स्वाहा सविता राष्ट्रगम् राष्ट्रपतिः राष्ट्रमस्मिन् यज्ञे यजमानाय ददातु स्वाहा ओषा विशाम् विट्पतिः विषमस्मिन् यज्ञे यजमानाय ददातु स्वाहा सरस्वती पुष्टिः पुष्टिपत्नी पुष्टिमस्मिन् यज्ञे यजमानाय ददातु स्वाहा पुष्टापशूनाम् विशुनानागुम् रूपकृद्रूपपतिः रूपेणास्मिन् यज्ञे यजमानाय पशून् ददातु स्वाहा स ईम् पाहि यरुजीषीतरुद्रः यशिप्रवान् वृषभो यो मतीनाम् योगोत्रभिद्वज्रभिर्द्यो हरिष्ठाः स इन्द्रचित्रागम् अभितृन्धिवाजान् आते सुष्मो वृषभ एतु पश्चात् ओत्तरागधरागा पुरस्तात् आ विश्वतो अभिसमे त्वर्वाङ्
इन्द्रद्युम्नकम् सुवर्वद्धे ह्यस्मे रोष्वस्मे पुरोरथम् इन्द्राय शूषमर्चत अभीकेचिदुलोककृत् सङ्गे समत्सुवृत्रः अस्माकम् बोधिचोदिता नभन्तामन्यकेषाम् जाकाभिधन्वसो इन्द्रम् वयगम् शुनासीरम् अस्मिन् यज्ञे हवामहे आवाजैरुपनोगमत् इन्द्राय शुनासीराय सृजाजुहुतनो हविः दुषताम् प्रतिमेधिरः प्रहव्यानि घृतवन्त्यस्मै हर्यश्वाय भरता सजोषाः इन्द्रत्वभिर्ब्रह्मणा वावृधानः शुनासीरे हविरिदञ्जुषस्व वयस्व पर्णा उपसेदुरिन्द्रम् प्रियमेधारिषयो नाधमानाः अबध्वान्तमोर्नुहि पोर्ध्यचक्षुः मुग्धस्मान् निधयेव बद्धान् बृहदिन्द्राजगायत मरुतो वृत्रहन्तमम् येन ज्योतिरचनयन्द्रता वृधः देवम् देवाय जागृवि कामिहैकाः कलिमे पतङ्गाः माम् छालाः कुलिपलिमा पतन्ति अनावृतेनाम् प्रथमन्तु देवाः सौपर्णम् चक्षुस्तनुवा विदेय एवावन्दस्ववरुणम् बृहन्तम् नमस्याधीरममृतस्य गोपाम् स नः शर्म त्र्यवरोधम् वियगुंसत् योऽयम् पातः स्वस्तिभिः सदा नः नाके सुपर्णमुपयत्पतन्तम् हृदावेनन्तो अभ्यचक्षतत्वा हिरण्यपक्षम् वरुणस्य दूतम् यमस्य योनौ सगुणम्भुरण्यम् सन्नो देवीरभिष्टये आपो भवन्तु पीतये शय्यारभिस्रवन्तु नः ईशानावार्याणाम् क्षयन्तीश्चर्षणीनाम् अपोयाचामि भेषजम् अप्सु मे सोम अब्रवीत् अन्तर्विश्वानि भेषजा अग्निम् च विश्वशम्भुवम् आपश्च विश्वभेषजीः यदप्सु ते सरस्वति गोष्वश्वेषु यन्मधो तेन मेवादिनेवति मुखमन्धि सरस्वति या सरस्वती वैशम्भल्या तस्याम् मेरास्व तस्यास्ते भक्षीय तस्यास्ते भोजिष्ठभाजो भोजास्म अहम् त्वदस्मि मदसि त्वमेतत् ममासि योनिस्तव योनिरस्मि ममैव सन्वहव्याल्यग्ने पुत्रः पित्रे लोककृज्जातवेदः इहैव सन्तत्र सन्तम् त्वाग्ने प्राणेन वाचा मनसा बिभर्मि तिरोमासन्तमायुर्मा प्रहासीत् ज्योतिषा त्वा वैश्वा नरेणोपतिष्ठे अयम् ते ज्योतिर्ऋत्विजः यतो जातो अरोचथाः तञ्जानन्नग्न आरोह अथानावर्धयारयिम् याते अग्ने यद्यजातनोस्तये ह्यारोहात्मात्मानम् गच्छावसूनि कण्वन्नस्मे नर्यापुरुणि यज्ञो भूत्वा यज्ञमासीदस्मायोनिम् जातवेदो भुव आजायमानः सक्षय एहि उपावरोह जातवेदः पुनस्त्वम् देवेभ्यो हव्यम् वहनः प्रजानन् आयुः प्रजागम् रजिमस्मासु धेहि अजस्रोदीरिः नो दुरोणे तमिन्द्रम् जोहवीमि मघवानमुग्रम् सर्त्रा दधा नम प्रतिष्कुतगुंशवागुंसि मगम् हृष्ठो गीर्भिराच यज्ञजो ववर्तत् राजेनो विश्वासुपथा कृणोतु वज्री त्रिकद्रुकेषु महिषो जवाशिरन्तु विशुष्मस्त्रिपत् सोममपि भद्विष्णुना सुतम् यथावशत् सयीम् ममादमहि कर्म कर्तवे महामुरम् सैनगुंसश्च देवम् देवः सत्यमिन्दुगुम् सत्य इन्द्रः इदद्यवि सर्वमारुग्णमद्रेः महिपाथः पूर्व्यगुम् सद्धियक्कः अग्रम् नयत्सुपद्यक्षराणाम् अच्छारवम् प्रथमा जानतीगात् विदद्गव्यगुम् सरमा दृढमूर्वम् येनानुकम् मानुषे भोजते विट् आये विश्वास्वपत्यानि चक्रुः कृण्वानासो अमृतत्वाय गातुम् त्वन्नृभिर्नृपते देवहूतौ
भूरेण हृत्वा हर्यश्वहगुंसि त्वन्नितस्यिं चुमुरिम् ध्वनिम् चास्वापयो दभीतये सुहन्तो एवापाहि प्रत्नथा मन्दतुत्वा श्रुधि ब्रह्मवावृधस्तोतगेर्भिः आविस्सौर्यम् कृणुहिपिहेषः जहिशत्रोगम् रभिगा इन्द्रतृन्धि अग्ने बाधस्व विमृधो नुदस्व अपामीभा अपरक्षागुंसि सेध अस्मात्समुद्राद्बृहतो दिवो नः अपाम्भूमानमुपनसृजेह यज्ञप्रतिष्ठसुमतौ शिषेवा त्वा वसूनि पुरुधाविशन्तो दीर्घमायुर्यजमानाय कृण्वन् अथामृते न जरितारमन्धि इन्द्रश्युनावद्वितनोति सीरम् संवत्सरस्य प्रतिमाणमेतत् अर्कस्य ज्योतिस्तदिदा सज्येष्ठम् संवत्सरगम् शुनवत्सीरमेतत् इन्द्रस्य राधः प्रयतम् पुरुत्मना तदर्करूपम् विमिमानमेति द्वादशारे प्रतितिष्ठतीद्वृषा अश्वायन्तो गव्यन्तो वाजयन्तः हवामहे त्वापगन्तवा आघोषन्तस्त्वा सुमतो न वाया वयमिन्द्रत्वा सुनगुम्भुवेम अत द्वितीयाष्टक षष्टमः प्रश्नः प्रारम्भः स्वाद्वीन् त्वा स्वादुना तीव्रान् तीव्रेण अमृतामृतेन मधुमतीम् मधुमता सृजामि सगुम् सोमेन सोमोऽस्यश्विभ्याहम् पक्ष्यस्व सरस्वत्यै पक्ष्यस्व इन्द्रायसुत्राम्णे पक्ष्यस्व परितोषिञ्चतासुतम् सोमो य उत्तमगुम् हविः गधन्वायो नर्यो अप्स्वन्तरा सुषाव सोममद्रिभिः पुनातु ते परिसृतम् सोमगुम् सूर्यस्य दुहिता वारेण शश्वतातनाः वायुः पोतः पवित्रेण प्राङ् सोमो अतिद्रुतः इन्द्रस्य युज्यः सखा वायुः पोतः पवित्रेण प्रत्याङ् सोमो अतिद्रुतः इन्द्रस्य युज्यः सखा ब्रह्मक्षत्रम् पवते तेज इन्द्रियम् सुरया सोमः सुत आसुतो मदाय शुक्रेण देवदेवताः पिपृद्धि रसेनान्नम् यजमानादधेः कुमिदङ्गयवमन्तो यवञ्चित् यथादान्त्यनुपूर्वम् वियूय विहेहेषाम् कृणुत भोजनानि ये बर्हिषो नमो भृत्यन्न जग्मः उपयामगृहेतोऽस्यश्विभ्याम् वादुष्टम् गृह्णामि सरस्वत्या इन्द्रायसुत्राम्णे एष देयो निस्तेजसे त्वा वीर्यायत्वा बलायत्वा तेजोऽसि तेजो मयिधेहि वीर्यमसि वीर्यम् मयिधेहि बलमसि बलम् मयिधेहि नानाहि वाम् देवहितकम् सदः कृतम् आसगम् सक्षाथाम् परमे व्योमन् सुरा त्वमसि सुष्मिणे सोम एषः मामाहिगुंसे स्वाम् योनिमाविशन् उपयामगृहेतोऽस्याश्विनम् तेजः सारस्वतम् वीर्यम् ऐन्द्रम् बलम् एष तेजो निर्मोदायत्वा आनन्दायत्वा महसे त्वा ओजोऽस्योजो मयिधेहि मन्युरसि मन्युम् मयिधेहि महोऽसि महो मयिधेहि सहोऽसि सहो मयिधेहि या व्याघ्रम् विषूचिका उभौ मृकम् च रक्षति श्येनम् पदत्रिणगुंसि गुम्हाम् सेमम् पात्रगुम्हसः संवृतस्थसम्माभद्रेण पृङ्क विवृतस्थविमापात्मनापृङ्क सोमो राजामृतगुम् सुतः ऋजेषेणाजहान्मृत्यम् ऋतेन सत्यमिन्द्रियम् विपालगुम् शुक्रमन्धसः इन्द्रस्येन्द्रियम् इदम् पदोमृतम् मधो सोममध्योऽव्यपिबत् छन्द्रसाहगुंसश्रुचिषत् ऋतेन सत्यमिन्द्रियम् अभ्यः क्षीरम् व्यपिबत् कृङ्गाङ्गिरसोधिया ऋतेन सत्यमिन्द्रियम् अन्नात्परिसृतो रसम् ब्रह्मणा व्यपिबत्क्षत्रम् ऋतेन सत्यमिन्द्रियम् रेतो मूत्रम् विजहाति योनिम् प्रविशदिन्द्रियम् गर्भो जरायुणावृतः
उल्बञ्जहादिजन्मना ऋतेन सत्यमिन्द्रियम् वेदेन रूपे व्यकरोत् सकासते प्रजापतिः ऋतेन सत्यमिन्द्रियम् सोमेन सोमो व्यपिबत् सुता सुतौ प्रजापतिः ऋतेन सत्यमिन्द्रियम् दृष्ट्वा रूपे व्याकरोत् सत्यावृते प्रजापतिः अश्रद्धामनृते दधात् श्रद्धागुम् सत्ये प्रजापतिः ऋतेन सत्यमिन्द्रियम् दृष्ट्वा परिसृतो रसम् शुक्रेण शुक्रम् व्यपिबत् अयः सोमम् प्रजापतिः ऋतेन सत्यमिन्द्रियम् पिपानगुम् शुक्रमन्धसः इन्द्रस्येन्द्रियम् इदम् पयोमृतम् मधो सुरावन्तम् बर्हिषदगुम् सुवीरम् यज्ञगुम् हिन्वन्ति महिषा नमोभिः दधानाः सोमम् दिवि देवतासो मदेमेन्द्रम् यजमानाः स्वर्काः यस्तेन सः सम्भृत ओषधीषु सोमस्य सुष्मः सुरजा सुतस्य तेन जिन्व यजमानम् मदेन सरस्वतीमश्विनामिन्द्रमग्निम् यमश्विनानमुचेरासुरादधि सरस्वत्यसनोदिन्द्रियाय इमन्तगुम् शुक्रम् मधुमन्तमिन्दुम् सोमगुम् राजानमिह भक्षयामि यदत्र रिक्तगुम् रसिनः सुतस्य यदिन्द्रो अपि बच्छतीभिः अहम् तदस्य मनसा शिवेन सोमगुम् राजानमिह भक्षयामि पितृभ्यस्वधाविभ्यस्वधा नमः पितामहेभ्यस्वधाविभ्यस्वधा नमः प्रपितामहेभ्यस्वधाविभ्यस्वधा नमः अक्षन् पितरः अमीमदन्तपितरः अतीतृपन्तपितरः अमीमृजन्तपितरः पितरः शुन्धध्वम् पुनन्तु मा पितरः सोम्यासः पुनन्तु मा पितामहाः पुनन्तु प्रपितामहाः पवित्रेण शतायुषा पुनन्तु मा पितामहाः पुनन्तु प्रपितामहाः पवित्रेण शतायुषा विश्वमायुर्व्यश्नवै अग्न आयोगुंषि पवसेऽग्ने पवस्व पवमानस्सु वर्जनः पुनन्तु मा देवजनाः जातवेदः पवित्रमद्यत्ते पवित्रमर्क्षिषि उभाभ्याम् देवसवितर्वैश्वदेवी पुनती ये समानाः समनसः इतरोजमराज्ये तेषाम् लोकस्वधानमः यज्ञो देवेषु कल्पताम् ये स जाताः समनसः जीवा जीवेषु मामकाः तेषाविश्रेर्मयि कल्पताम् अस्मिन् लोके शतगुम् समाः द्वे सूर्ये अशृणवम् विदृणाम् अहम् देवानामृतमर्त्यानाम् याभ्यामिदम् विश्वमे जत्समेति यदन्तरा पितरम् मातरम् च इदगुम् हविः प्रजननम् मे अस्तु दशवीरगुम् सर्वगणग्रः स्वस्तये आत्मसनि प्रजासनि अश्वसन्यभजसनि लोकसनि अग्निः प्रजाम् बहुलाम् मे करोतु अन्नम् पयोरेतो अस्मासु धत्त राजस्पोषमिषमूर्जमस्मासु दीधरत्स्वाहा शीसेन तन्त्रम् मनसा मनीषिणः पूर्णासूत्रेण कवयो भजन्ति अश्विना यज्ञगुम् सविता सरस्वती इन्द्रस्य रूपम् वरुणोऽभिषज्यन् तदस्य रूपममृतगुम् शचीभिः तिस्रो दधुर्देवताः सगुम् रराणाः लोमानिषष्पैर्बहुधानतोक्मभिः त्वगस्य मागुम् समभवन्नलाजाः तदश्विनाभिषजा रुद्रवर्तने सरस्वती वयति पेशो अन्तरः अस्थिमज्जानम् मासरैः कारोतरेण दधतो गवान् त्वचि सरस्वती मनसा पेशलम् वसु नासत्याभ्याम् वयति दर्शतम् वपुः रसम् परिसृता नरोहितम् नग्नहुर्धीरस्तसरन्नवेम अयसा शुक्रममृतम् जनित्रम् सुरजामोत्राज्जनयन्त्यरेतः अपामतिम् दुर्मतिम् बाधमानाः ऊवध्यम् वातकुम् सगुवन्तदारात् इन्द्रः सुत्रामाहृदयेन सत्यम् पुरोणाशेन सविता जजान यकृत्क्लोमानम् वरुणोऽभिषज्यन् मतस्नेवायव्यैर्मविनातिपित्तम् आन्द्राणि स्थाले मधुपिन्वमाना गुदापात्राणि सुदुघानधेनुः श्येनस्य पत्रम् न प्रीहा शचीभिः आसन्दीनाभिरुदरन्न माता कुम्भोपनिष्ठर्जनिता शचीभिः
यस्मिन्नग्रेयोऽन्याङ्गर्भो अन्धः प्राशीर्व्यक्तः शतधार उत्सः दुहेन कुम्भेन स्वधाम् पितृभ्यः मुखगुंसदस्य शिर इत्सदेन जिह्वा पवित्रमश्विना सगुं सरस्वती च पन्नपायुर्भिषगस्य बालः वस्त्यर्नशेपो हरसातरस्वी अश्वेभ्याम् चक्षुरमृतम् ग्रहाभ्याम् छागेन तेजो हविषा श्रुतेन पक्ष्माणि गोधूमैः क्वलैरुतानि एषो न शुक्लमसितम् वसाते अविर्नमेषो न सिवीर्याय प्राणस्य पन्था अमृतो ग्रहाभ्याम् सरस्वत्युपवाकैर्व्यानम् नस्यानि बर्हिर्बदरेर्जजान इन्द्रस्य रूपमृषभो बलाय कर्णाभ्या विश्रोत्रममृतम् ग्रहाभ्याम् यवानबर्हिर्भ्रुवि केसराणि कर्कन्धुजज्ञे मधुसारघम् मुखात् आत्मन्नुपस्थेन मृगस्य लोम मुखे श्मश्रोणिन व्याघ्रलोमम् केशानशीर्षण यशसे श्रीशिखा श्रीगंहस्य लोम त्रिशिरिन्द्रियाणि अङ्गान्यात्मन्भिषजातदश्विना आत्मानमङ्गैः समधात् सरस्वती इन्द्रस्य रूपगम् सतमानमायोः चन्द्रेण ज्योतिरमृतम् दधाना सरस्वतीयोऽन्याङ्गर्भमन्तः अश्वेभ्याम् पत्नी सुकृतम् बिभर्ति अपागुम्रसेन वरुणो न साम्ना इन्द्रग्श्रियै जनयन्नप्सुराजा ते चः पशूनागुम् हविरिन्द्रियावत् परिसृतापयसा सारघम् मधो अश्वेभ्याम् दुग्धम् विषजा सरस्वत्या सुता सुताभ्याम् अमृतः सोमगिन्दुः मित्रोऽसि वरुणोऽसि समहम् विश्वैर्देवैः क्षत्रस्य नाभिरसे क्षत्रस्य योनिरसे स्यो नामासीद सुषदामासीद मा त्वा हिगुंसीत् मामाहिगुंसीत् निषसादधृतव्रतो वरुणः अस्त्यास्वा साम्राज्याय सुक्रतुः देवस्य त्वासविदुः प्रसवे अश्विनार्बाहुभ्याम् ओष्णाहस्ताभ्याम् अश्विनोर्भेषज्येन तेजसे ब्रह्मवर्चसायाभिषिञ्चामि देवस्य त्वासविदुः प्रसवे अश्विनार्बाहुभ्याम् ओष्णाहस्ताभ्याम् सरस्वत्यै भेषज्येन वीर्यायान्नाद्यायाभिषिञ्चामि देवस्य त्वासविदुः प्रसवे अश्विनार्बाहुभ्याम् ओष्णाहस्ताभ्याम् इन्द्रस्येन्द्रियेण श्रियैयशसे बलायाभिषिञ्चामि कोऽसि कतमोऽसि कस्मै त्वाकाय त्वा स्वश्लोका सुमङ्गला सत्यराजा शिरो मे श्रीः यशो मुखम् द्विषः केशाश्चश्मश्रूणि राजा मे प्राणामृतम् सम्राट् चक्षुः विराट् श्रोत्रम् जिह्वा मे भद्रम् वाङ्महः मनोमन्योः स्वराड्भामः मोदाः प्रमोदा अङ्गुलीरङ्गानि चित्तम् मे सह बाहो मे बलमिन्द्रियम् हस्तौ मे कर्म वीर्यम् आत्मा क्षत्रमुरो मम पृष्टेर्मे राष्ट्रमुदरमगुंसौ ग्रीवाश्च श्रोण्यौ ऊरु अरत्नि जानुनी दिशो मेऽङ्गानि सर्वतः नाभिर्मे चित्तम् विज्ञानम् पायुर्मे पचितिर्भसत् आनन्दनन्दा पाण्डौ मे भगः सौभाग्यम् वसः जङ्घाभ्याम् मध्याम् धर्मोऽस्मि इशिराजा प्रतिष्ठितः प्रतिक्षत्रे प्रतिष्ठामि राष्ट्रे प्रत्यश्वेषु प्रतिष्ठामि गोषु प्रत्यङ्गेषु प्रतिष्ठाम्यात्मन् प्रतिप्राणेषु प्रतिष्ठामि पुष्टे प्रतिद्या वा पृथिव्योः प्रतिष्ठामि यज्ञे त्रया देवा एकादश त्रयस्त्रिपुंसासुराधसः बृहस्पतिपुरोहिताः देवस्य सवितुः सवे
देवादेवैरवन्तु मा प्रथमा द्वितीयैः द्वितीयास्तृतीयैः तृतीयाः सत्येन सत्यम् यज्ञेन यज्ञो यजुर्भिः यजोगुंषि सामभिः सामान्यृग्भिः रचो याज्याभिः याज्यावषट्कारैः षट्कारा आहुतिभिः आहुतयो मे कामान् समर्थयन्तो भूस्वाहा लोमानि प्रयतिर्मम त्वन्मानतिरागतिः मागुंसम् म उपनतिः अस्वस्थि मज्जाम आनतिः यद्देवादेवहेडनम् देवासश्च कृमा वयम् अग्निर्मा तस्मादेन सह विश्वान्वंशत्वगंहसः यदि वागदिनक्तम् येनागुंसि च कृमा वयम् वाजुर्मा तस्मादेन सह विश्वान्वंशत्वगंहसः यदि जाग्रद्यदि स्वप्ने येनागुंसि च कृमा वयम् सूर्यो मा तस्मादेन सह विश्वान्मुञ्चत्वगंहसः यद्ग्रामे यदरण्ये यत्सभायाम् यदिन्द्रिये यच्छूद्रे यदर्ये येनश्च कृमा वयम् यदेकस्याधिधर्मणि तस्यावयजनमसि यदापो अभ्रिया वरुणेति शपामहे ततो वरुणनो मुञ्च अवभृथनिचङ्कुणनि चेरुलसिनिचङ्कुण अवदेवैर्देवकृतमेनो याड् अवमर्त्यैर्मर्त्यकृतम् पुरारा नो देवऋषस्पाहि सुमित्रा न आप ओषधयः सन्तो दुर्मित्रास्तस्मै भूयासुः योऽस्मान्देष्टि यञ्च वयम् विष्मः द्रुपदादिवेन्मुचानः स्मिन्नस्नात्रीमलादिव भूतम् पवित्रेणेवाज्यम् आपश्यन्धन्तु मैनसः उद्वयन्तमसस्परि पश्यन्तो ज्योतिरुत्तरम् देवम् देवत्रासौर्यम् अगन्मज्योतिरुत्तमम् प्रतिजितो वरुणस्य पाशः प्रत्यस्तो वरुणस्य पाशः एधोऽस्येधिषीमहि समिदसि तेजोऽसि तेजोमयि धेहि अपो अन्वचारिषम् वसेन समसृक्ष्महि अयस्वागुम् अग्न आगमम् तम् मासकुम् सृजवर्चसा प्रजया च धनेन च समापवर्ति पृथिवी समुषाः समुसूर्यः समु विश्वमिदम् जगत् वैश्वानरज्योतिर्भूयासम् विभुम् कामम् यश्नवै भूस्वाहा होतायक्षत्समिधेन्द्रमिडस्पदे नाभा पृथिव्या अधि इमो वर्ष्मान् समिध्यते ओजिष्ठश्चर्षणी सहान् वेत्वाद्यस्य होतर्विज होतायक्षत्तनूनपातम् ओतिभिर्जेतारमपराजितम् इन्द्रम् देवगुम् सुवर्विदम् पथिभिर्मधुमत्तमैः नराशगुंसेन तेजसा वेत्वाद्यस्य होतर्विज होतायक्षदिडाभिरिन्द्रमीडितम् आजुह्वानममर्त्यम् देवो देवैः सवीर्यः वज्रहस्तः पुरन्दरः वेत्त्वाज्यस्य होतर्गज होतायक्षद्बर्हिषीन्द्रम् दिषद्वरम् ऋषभम् नर्यापसम् वसुभिरुद्रैरादित्यैः स युग्भिर्बर्हिरासदत् वेत्त्वाज्यस्य होतर्गज होतायक्षदो जो न वीर्यम् स होद्वार इन्द्रमवर्धयन् सुप्रायणाविश्रयन्तामृतावृधः द्वार इन्द्राय मेधुषे वियन्ताज्यस्य होतर्यज होतायक्षदुषे इन्द्रस्य धेनो सुदुभे मातरौ मही स वातरौ न तेजसि वत्समिन्द्रमवर्धताम् गीतामाज्यस्य होतर्यज होतायक्षद्दैव्या होतारा भिषजा सखाया हविषेन्द्रम् भिषज्यतः कवी देवो प्रचेतसौ इन्द्राय धत्त इन्द्रियम् वीतामाज्यस्य होतर्यज होतायक्षत्तिस्रो देवीः त्रयस्त्रिधातवोपसः इडा सरस्वती भारती महेन्द्रपत्नीर्हविष्मतीः वियन्त्वाज्यस्य होतर्यज होतायक्षत्वष्टारमिन्द्रम् देवम्
शिषजगुम् सुयजम् घृतश्रियम् पुरुरोपगुम् सुरेतसम् मघोनिम् इन्द्राय त्वष्टा दधदिन्द्रियाणि देत्वाज्यस्य होतर्य च होताय क्षद्वनस्पतिम् शमितारगुम् शतक्रतुम् धिजोर्जोष्टारमिन्द्रियम् मद्धासमञ्जन् पथिभिः सुगेभिः सदाति हव्यम् मधुना घृतेन एत्वाज्यस्य होतव्य च होतायक्षदिन्द्रज्ञः स्वाहाज्यस्य स्वाहा मेधसः स्वाहा स्तोकानाम् स्वाहा स्वाहा घृतीनाम् स्वाहा हव्यसोक्तीनाम् स्वाहा देवागुम् आज्यवान् स्वाहेन्द्रगम् होत्राद्युषाणाः इन्द्र आज्यस्य वियन्तो होतर्यज समिद्ध इन्द्र उषसामनीके पुरोरुचापोर्वकृद्वाभिधानः त्रिभिर्देवैस्त्रिगुंशता वज्रबाहुः जघानवृत्रम् विदुरो ववार नराशगुंसः प्रतिशूरो विमानः तनो न पात् प्रतियज्ञस्य धाम गोभिर्वपावान्मधुना समञ्जन् हिरण्यैश्चन्द्रे यजति प्रचेताः ईडितो देवैर्हरिभागुम् अभिष्टिः आजुह्वानो हविषा शर्धमानः पुरन्दरो मघवान् वज्रबाहुः आजातु यज्ञमुपनो जुषाणः जुषाणो बर्हिर्हरिवान्न इन्द्रः प्राचीनगुंसे दत्प्रदिशा पृथिव्याः पुरव्यचाः प्रथमानग्स्यानाम् आदित्यैरक्तम् वसुभिः सजोषाः इन्द्रम् दुरः कवश्यो धावमानाः वृषाणङ्यन्त जनजः सुपत्नेः द्वारो देवीरभितो विश्रयन्ताम् सुवीरा वीरम् प्रथमानामहोभिः उषासा नक्ता बृहते बृहन्तम् अयस्वते सुदुभेषु रमिन्द्रम् एषस्वती तन्तुना संयजन्ति एवानाम् देवम् गजतः सुरुक्मे दैव्याभिमाना मनसा पुरुत्रा होतारामिन्द्रम् प्रथमा सुवाचा मूर्धनयज्ञस्य मधुना दधाना प्राचीनम् ज्योतिर्हविषा वृधातः तिस्रो देवेर्हविषा वर्धमानाः इन्द्रम् जुषाणामृषणम् न पत्नेः अच्छिन्नम् तन्तुम् पयसा सरस्वती इडा देवी भारते विश्वतोऽर्तिः त्वष्टा दधदिन्द्राय सुष्मम् अपाकोचिष्टर्यशसे पुरोणि वृषाय जन्वृषणम् भूरिरेताः मूर्धनयज्ञस्य समनक्तु देवान् वनस्पतिरवसृष्टो न पाशैः त्वन्यासमञ्जन्क्षमिता न देवः इन्द्रस्य हव्यैर्जठरम् वृणानः सदाति हव्यम् मधुना घृतेन स्तोकानामिन्दुम् प्रतिशूर इन्द्रः वृषायमानो वृषभस्तु राशात् धृतपृषा मधुना हव्यमुन्दन् मूर्धनयज्ञस्य जुषता विस्वाहा आचर्षणि प्राविवेशयन्मा तगुम् सध्रीचेः सत्यमित्तन्नत्वा वागुम् अन्यो अस्ति इन्द्रदेवो न मर्त्योज्यायान् अहम् न हिम् परिषया न मर्णः अपासृजोपो अच्छा समुद्रम् प्रससाहिषे पुरोहोतशत्रोन् ज्येष्ठस्ते सुष्म इह रातिरस्तो इन्द्राभरदक्षिणे नामसूने पतिस्सिन्धो नामसि रेवतीनाम् सशे वृधमधिधाद्युम्नमस्मे महि क्षत्रम् च नाषाडिन्द्रतव्यम् रक्षा च नो मघो नः पाहि सूरीन् राये च न स्वमत्या इषेधाः एवम् बर्हिरिन्द्रगम् सुदेवम् देवैः वीरवत्सीर्णम् वेद्यामवर्धयत् वस्तोर्भृतम् प्राक्तोर्भृतम् राजा बर्हिष्मतोऽत्यगात् वसुवने वसुधेयस्य वेतु यज देवेर्द्वार इन्द्रगम् सङ्घाते विड्वीर्यामन्नवर्धयन् आवत्सेन तरुणेन कुमारेण च मे पिता अपार्पाणम् रेणुककाटम् नुदन्ताम् वसुवने वसुधेयस्य वियन्तु यज देवी उषासानक्ता इन्द्रम् यज्ञे प्रयत्यह्वेताम् दैवेर्विषः प्रायासिष्टाम् सुप्रीते सुधिते अभूताम्
वसुवने वसुधेयस्य वीताञ्जज देवी जोष्णे वसुधिति देवमिन्द्रमवर्धताम् अयाव्यन्याघाद्वेषागुंसि आन्यावाक्षेद्वसुवार्याणि यजमानाय शिक्षिते वसुवने वसुधेयस्य वीताञ्जज देवी ऊर्जाहुते दुःखे सुदुःखे पयसेन्द्रमवर्धताम् इषमोर्जमन्या वाक्षीत् सद्धिगुं सपीति मन्या नवेनपोर्वन्दयमाने पुराणे ननवम् अधातामोर्जमोर्जाहुते वसुवार्याणि यजमानाय शिक्षिते वसुवने वसुधेयस्य वीताञ्जज देवादेव्याहोतारा देवमिन्द्रमवर्धता हताधशगुंसावाभाष्टाम् वसुवार्याणि यजमानाय शिक्षितौ वसुवने वसुधेयस्य वीताङ्गज देवेस्तिस्रस्तिस्रो देवेः पतिमिन्द्रमवर्धयन् अस्पृक्षद्भारते दिवम् रुद्रैर्यज्ञगुं सरस्वते क्रीडा वसुमते गृहान् वसुवने वसुधेयस्य वियन्तु यज देव इन्द्रोरराशगुंसः त्रिवरोधस्त्रिबन्धुरः देवमिन्द्रमवर्धयत् सदेन शितिपृष्ठानामाहितः सहस्रेण प्रवर्तते मित्रावरुणेदस्य होत्रमर्हतः बृहस्पतिस्तोत्रम् अश्विनाध्वर्यवम् वसुवने वसुधेयस्य वेतुगज देव इन्द्रो वनस्पतिः हिरण्यपर्णो मधुशाखः सुपिप्पलः देवमिन्द्रमवर्धयत् दिवमग्रेणाप्राद् आन्तरिक्षम् पृथिवीमदृगुम्हेत् वसुवने वसुधेयस्य वेतुगज देवम् बर्हिर्वारिकीनाम् देवमिन्द्रमवर्धयत् स्वासस्थमिन्द्रेणासन्नम् अन्या बर्हीगृष्यभ्यभूत् वसुवने वसुधेयस्य वेतुगज देवो अग्निःसृष्टकृत् देवमिन्द्रमवर्धयत् स्विष्टम् कुर्वान् सृष्टकृत् सृष्टमद्यकरोदुनः वसुवने वसुधेयस्य वेतुगज होतायक्षत्समिधाग्निमिडस्पदे अश्विनेन्द्रगुम् सरस्वतीम् अजोधूम् रोन गोधूमैः क्वलैर्भेषजम् मधुशश्मैर्न तेज इन्द्रियम् पयः सोमः परिसृता घृतम् मधो नियन्ताद्यस्य होतर्यज होतायक्षत्तनूनपात् सरस्वती अविर्मेषो न भेषजम् अथा मधुमताभरन् अश्विनेन्द्राय वीर्यम् बदरैरुपवाताभिर्भेषजन्तोक्मभिः पयः सोमः परिसृता घृतम् मधो नियन्वाद्यस्य होतर्यज होतायक्षन्नराशकम् सन्ननग्नहुम् पतिगुम् सुरायै भेषजम् मेषः सरस्वतीभिषक् रथो न चन्द्र्यश्विनार्वपा इन्द्रस्य वीर्यम् बदरैरुपवाताभिर्भेषजन्तोक्मभिः पयः सोमः परिसृता घृतम् मधो नियन्त्वाद्यस्य होतर्यज होतायक्षदिडेडित आजुह्वानः सरस्वतीम् इन्द्रम् बलेन वर्धयन् ऋषभेण गवेन्द्रियम् अश्विनेन्द्राय वीर्यम् यवैः कर्कन्धुभिः मधुराजैर्नमासरम् पयः सोमः परिसृता घृतम् मधो नियन्त्वाद्यस्य होतर्यज होतायक्षद्बर्हिः सुष्टरीमोर्णमृदाः भिषङ्ना सत्या भिषजाश्विनाश्वा शिशुमती भिषग्धेनुः सरस्वती भिषग्दुह इन्द्राय भेषजम् पयः सोमः परिसृता घृतम् मधो नियन्त्वाद्यस्य होतर्यज होतायक्षद्दुरो दिशः कपश्यो न व्यचस्वतीः अश्विभ्यान्न दुरो दिशः इन्द्रो न रोदसी दुःखे दुःखे कामान् सरस्वती अश्विनेन्द्राय भेषजम् शुक्रम् न ज्योतिरिन्द्रियम् पयः सोमः परिसृता घृतम् मधो नियन्त्वाद्यस्य होतर्यज होतायक्षत्सुपेशोषेण कन्दिवा अश्विना सञ्जानाने स
समञ्जाते सरस्वत्या द्विषिमिन्द्रेण भेषजम् श्येनो न रजसा हृदा अयः सोमः परिसृता घृतम् मधु नियन्द्वाद्यस्रहोदर्यज होता यक्षद्दैव्या होताराभिषजाश्विना इन्द्रन्न जागृवेदिवानत्रन्न भेषजैः शूषकुम् सरस्वतीभिषग् शीसेन दुह इन्द्रियम् अयः सोमः परिसृता घृतम् मधु वियन्त्वाज्यस्य होतर्यज होता यक्षत्तिस्रो देवीर्न भेषजम् त्रयस्त्रिधातवोपसः रूपमिन्द्रे हिरण्ययम् अश्विने डानभारती वाचा सरस्वती मह इन्द्राय दधुरिन्द्रियम् अयः सोमः परिसृता घृतम् मधु वियन्त्वाज्यस्य होतर्यज होता यक्षत्वसारमिन्द्रमश्विनाः भिषजन्न सरस्वतीम् ओजो न ज्योतिरिन्द्रियम् नृको नरभसो भिषग् यशस्वरया भेषजम् श्रयानमासरम् अयः सोमः परिसृता घृतम् मधु वियन्त्वाज्यस्य होतर्यज होता यक्षद्वनस्पतिम् समितारगम् शतक्रतुम् भीमन्न मन्युगुम् राजानम् व्याघ्रन्नमसाश्विनाभावम् सरस्वतीभिषक् इन्द्राय दुह इन्द्रियम् अयः सोमः परिसृता घृतम् मधु नियन्त्वाज्यस्य होतर्यज होता यक्षदग्निभ्यः स्वाहाज्यस्य स्तोकानाम् स्वाहा मेधसाम् पृथग् स्वाहा छागमश्विभ्याम् स्वाहा मेषगम् सरस्वत्यै स्वाहर्षभमिन्द्राय सिंहाय सहसेन्द्रियम् स्वाहाग्निर्नभेषजम् स्वाहा सोममिन्द्रियम् स्वाहेन्द्रगुम् सुत्रामाणगुम् सवितारम् वरुणम् भिषजाम्पतिम् स्वाहा वनस्पतिम् प्रियम् वाचो न भेषजम् स्वाहा देवागुम् आज्यमान् स्वाहाग्निगुम् होत्राजुषाणो अग्निर्भेषजम् अयः सोमः परिसृता घृतम् मधु नियन्त्वाज्यस्य होतर्यज होता यक्षदश्विना सरस्वतीमिन्द्रगुम् सुत्रामाणम् इमे सोमाः सुरामाणः छादैर्न मेषैरृषभैः सुताः शष्पैर्न कोक्मभिः लाजैर्महस्वन्तः मदामासरेण परिष्कृताः शुक्राः पयस्वन्तो मृताः प्रस्थिता वो मधुश्च्युतः तानश्विना सरस्वतीन्द्रः सुत्रामावृत्रः जुषन्तागुम् सौम्यम् मधो पिबन्तो मदन्तो वियन्तो सोमम् होतर्यज समिद्धो अग्निरश्विना तप्तो घर्मो विराट्सुतः दुहे धेनुः सरस्वती सोमगुम् शुक्रमिहेन्द्रियम् तनोपाभिषजा सुते अश्विनो भा सरस्वती मध्वारजागुंसेन्द्रियम् इन्द्राय पथिभिर्वहान् इन्द्रायेन्दुगुम् सरस्वती नराशगुंसेन नग्नहुः अधातामश्विना मधु भेषजम् भिषजा सुते आजुह्वाना सरस्वती इन्द्रायेन्द्रियाणि वीर्यम् क्रीडाभिरश्विनाविषम् समोर्जगुम् सगुम् रयिन्दधुः अश्विना नमुचे सुतम् सोमगुम् शुक्रम् परिसृता सरस्वती तमाभरत् बलिविषेन्द्राय पातवे कवश्यो न व्यचस्वतीः अश्विभ्याम् न दुरोदिशः इन्द्रो न रोदसी दुघे दुहे कामान् सरस्वती उषासा नक्तमश्विना दिवेन्द्रगुम् सायमिन्द्रियैः सञ्जानाने सुपेशसा समञ्जाते सरस्वत्या पातन्नो अश्विना दिवा पाहि नक्तगुम् सरस्वति देव्या होताराभिषजा पातमिन्द्रगुम् सचा सुते तिस्रस्त्रेधा सरस्वती अश्विना भारतीडा ते प्रम् परिसृता सोमम् इन्द्राय सुषवर्मदम् अश्विना भेषजम् मधु भेषजन्नः सरस्वती इन्द्रे त्वष्टाय शश्रियम् रूपगुम् रूपमधुसुते ऋतुथेन्द्रो वनस्पतिः
शशमानः परिसृताः कीलालमश्यभ्याम् मधु दुहे धेनुः सरस्वती गोभिर्न सोममश्विना मासरेण परिष्कृताः समधातागुम् सरस्वत्या स्वाहेन्द्रे सुतम् मधु अश्विना हविरिन्द्रियम् नमुचेऽर्धिया सरस्वती आ शुक्रमासुराद्वसो मघमिन्द्रायजभिरे यमश्विना सरस्वती हविषेन्द्रमवर्धयन् सविभेदबलम् मघम् नमुचावासुरे स च तमिन्द्रम् पशवस्य च अश्विनो भा सरस्वती दधाना अभ्यनोषत हविषा यज्ञमिन्द्रियम् यगिन्द्र इन्द्रियम् दधुः सविता वरुणो भगः ससुत्रामा हविष्पतिः यजमानाय सश्चत सविता वरुणो दधत् यजमानाय दाशुषे आदत्तनमुचेऽर्वसु सुत्रामा बलमिन्द्रियम् वरुणः क्षत्रमिन्द्रियम् भगेन सविताश्रियम् सुत्रामा यशसा बलम् दधाना यज्ञमाशत अश्विना गोभिरिन्द्रियम् अश्वेभिर्वीर्यम् बलम् हविषेन्द्रगुम् सरस्वती यजमानमवर्धयन् ताना सत्या सुपेशसा हिरण्यवर्तनीनराः सरस्वती हविष्मती इन्द्रकर्म सुनोवत ताभिषजा सुकर्मणा सा सुदुघा सरस्वती सवृत्रः शतक्रतुः इन्द्राय दधुरिन्द्रियम् देवम् बर्हिः सरस्वती सुदेवमिन्द्रे अश्विना तेजो न चक्षुरक्ष्योः बर्हिषा दधुरिन्द्रियम् वसुवने वसुधेयस्य वियन्तु यज देवीर्द्वारो अश्विना भिषजेन्द्रे सरस्वती प्राणन्न वीर्यन्नसि द्वारो दधुरिन्द्रियम् वसुवने वसुधेयस्य वियन्तु यज देवी उषासावश्विना भिषजेन्द्रे सरस्वती बलन्न वाचमास्ये उषाभ्यान्दधुरिन्द्रियम् वसुवने वसुधेयस्य वियन्तु यज देवी जोष्ट्री अश्विना सुत्रामेन्द्रे सरस्वती श्रोत्रन्न कर्णयोर्यशः जोष्ट्रीभ्यान्दधुरिन्द्रियम् वसुवने वसुधेयस्य वियन्तु यज देवी ऊर्जाहुते सुभे सुदुघे अयसेन्द्रगुम् सरस्वत्यश्विनाभिषजावत शुक्रन्न ज्योतिस्तनजोराहुते धत्त इन्द्रियम् वसुवने वसुधेयस्य वियन्तु यज देवा देवानाम् भिषजा होतारामिन्द्रमश्विना षट्कारैः सरस्वती विषिन्न हृदये मतिम् होदृभ्यान्दधुरिन्द्रियम् वसुवने वसुधेयस्य वियन्तु यज देवीस्तिस्रस्तिस्रो देवीः सरस्वत्यश्विना भारतीडाः शूषण्णमध्येनाभ्याम् इन्द्राय दधुरिन्द्रियम् वसुवने वसुधेयस्य वियन्तु यज देव इन्द्रो नराशगुंसः त्रिवरोधः सरस्वत्याश्विभ्यामीयते रथः रेतो न रूपममृतम् जनित्रम् इन्द्राय त्वष्टा दधदिन्द्रियाणि वसुवने वसुधेयस्य वियन्तु यज देव इन्द्रो वनस्पतिः हिरण्यपर्णो अश्विभ्याम् सरस्वत्या सुपिप्पलः इन्द्राय पच्यते मधो ओजो न ज्योतिमृषभो न भामम् वनस्पतिर्नो दधदिन्द्रियाणि वसुवने वसुधेयस्य वियन्तु यज देवम् बर्हिर्वारितीनाम् अध्वरेऽस्तीर्णमश्विभ्याम् ऊर्णम् रदाः सरस्वत्याः स्योनमिन्द्रते सदः ईशायै मन्युगुम् राजानम् बर्हिषा दधुरिन्द्रियम् वसुवने वसुधेयस्य वियन्तु यज देवो अग्निसृष्टकृत देवायक्षद्यथा यथम् होतारामिन्द्रमश्विना वाचा वाचगुम् सरस्वती अग्निगुम् सोमग्र्यश्रेष्टकृत् श्रेष्ट इन्द्रः सुत्रामा सविता वरुणोऽभिषक् इष्टो देवो वनस्पतिः सृष्टा देवा आज्यवाः इष्टो अग्निरग्निः होता होत्रे श्रेष्टकृत् यशो न दधदिन्द्रियम् ऊर्जमपचितिग्स्वधाम् वसुवने वसुधेयस्य वियन्तु यज अग्निमद्यहोतारमवृणीत
अयगम् सुता सुते यजमानः पचन्पत्तेः पचन्पुरोडाशान् गृह्णन् ग्रहान् बध्नन् अश्यभ्याञ्छागुम् सरस्वत्या इन्द्राय बध्नान् सरस्वत्यैमेषमिन्द्रायाश्यभ्या बध्नन्निन्द्राय ऋषभमश्यभ्यागुम् सरस्वत्यै सोपस्था अद्य देवो वनस्पतिरभवत् अश्यभ्याञ्छागेन सरस्वत्या इन्द्राय सरस्वत्यैमेषेणेन्द्रायाश्वभ्या इन्द्रायऋषभेणाश्वभ्यागम् सरस्वत्यै अक्षग्रस्तान्मेदस्तः प्रतिपचताग्रभीषुः अवीवृधन्तग्रहैः अपादामश्विना सरस्वतीन्द्रसुत्रामावृत्रः सोमान् स्वाम्नः उपो उक्थामदाश्रोद्विमदा अदन् अवीवृधन्ताङ्गोषैः त्वामद्यर्ष आर्षेयर्षीणान्नपादवृणीत अयगुम् सुता सुते यजमानः बहुभ्य आसङ्गतेभ्यः एष मे देवेषु वसुवार्यायक्ष्यत इति ताया देवा देवदानान्यदुः तान्यस्मा आचशास्व आचगुरस्व इषितश्च होतरसि भद्रवाच्याय प्रेषितो मानुषः सोक्तवाकाय सोक्ता ब्रूहि उषन्तस्त्वाह वामः आनो अग्ने सुकेतुना त्वगुं सोममहे भगन् त्वगुं सोम प्रचिकितो मनीषा त्वया हि नः पितरः सोमपूर्वे त्वगुं सोम पितृभिः संविधानः बर्हिषदः पितर आहम् पितॄन् उपहूताः पितरोऽग्निष्वात्ताः पितरः अग्निष्वात्ता नृतुमतो हवामहे नराशगुंसे सोमपीथं य आशुः तेनो अर्वन्तः सुहवा भवन्तो सन्नो भवन्तो द्विपदेशम् चतुष्पदे ये अग्निष्वात्ता येनग्निष्वात्ताः अगुम्होमुचः पितरः सोम्यासः परे वरे मृतासो भवन्तः अधिब्रुवन्तु ते अवन्त्वस्मान् न्याये दुग्धे जुषमाणाः करम्भम् उदीराणावरे परे च अग्निष्वाप्ता ऋतुभिः संविधानाः इन्द्रवन्तो हविर्गञ्जुषन्ताम् यदग्ने कव्यवाहनत्वमग्न ईडितो जातवेदः मातली कव्यैः एता त्रिमुर्देवत्रा जेहमानाः ओत्रावृधस्तोमतष्टासो अर्कैः आग्नेयाहि सुविदत्रेभिरर्वाङ् सत्यैः कव्यैः पितृभिर्घर्मसद्भिः हव्यवाहमजरम् पुरप्रियम् अग्निम् घृतेन हविषा सपर्यन् उपासदम् कव्यवाहम् पितृणाम् स नः प्रजाम् वीरवतीगुम् समृण्वतो होता यक्षदिडस्पदे समिधानम् महद्यशः सुषमिद्धम् वरेण्यम् अग्निमिन्द्रम् वयोधसम् गायत्रीम् छन्द इन्द्रियम् त्र्यभिङ्गाम् वयोदधत् वेत्वाज्यस्य होतर्यज होतायक्षच्छुचिव्रतम् तनूनपातमुद्भिदम् यङ्गर्भमदितिर्दधे शुचिमिन्द्रम् वयोधसम् उष्णिहम् छन्द इन्द्रियम् नित्यवाहङ्गाम् वयोदधत् वेत्वाज्यस्य होतर्यज होतायक्षदीडेण्यम् ईडितम् वृत्रहन्तमम् इडाभिरीड्यगुंसः सोममिन्द्रम् वयोधसम् अनुष्टुभम् छन्द इन्द्रियम् त्रिवत्सङ्गाम् वयोदधत् वेत्वाज्यस्य होतर्यज होतायक्षत्सुबर्हिषदम् पोषण्वन्तममर्त्यम् सीदन्तम् बर्हिषि प्रिये अमृतेन्द्रम् वयोधसम् बृहतीम् छन्द इन्द्रियम् पञ्चाभिङ्गाम् वयोदधत् वेत्वाज्यस्य होतर्यज होतायक्षद्यचस्वतेः सुप्रायणारुतावृधः द्वारो देवेरहिरण्ययेः ब्रह्माण इन्द्रम् वयोधसम् पङ्क्तिम् छन्द इहेन्द्रियम् तुर्यवाहङ्गाम् वयोदधत् वेत्वाज्यस्य होतर्यज होतायक्षत्सुपेशसे सुशिल्पे बृहतीभ्ये न तोषासा न दर्शते
विश्वमिन्द्रम् वयोधसम् त्रिष्टुभञ्छन्द इन्द्रियम् पष्ठवाहङ्गारम् वयो दधत् वेत्वाज्यस्य होतर्यज होताय क्षत्प्रचेतसा देवानामुत्तमम् यशः होतारादेव्या कवी सयुजेन्द्रम् वयोधसम् जगतीञ्छन्द इहेन्द्रियम् अनड्वाहङ्गाम् वयोदधत् वेत्वाज्यस्य होतर्यज होताय क्षत्पेशस्वतेः तिस्रो देवीर्हिरण्ययेः भारतेर्बृहतेर्महेः पतिमिन्द्रम् वयोधसम् विराजञ्छन्द इहेन्द्रियम् धेनुङ्गान्नवयोदधत् वेत्वाज्यस्य होतर्यज होतायक्षत्सुरेतसम् पृष्टारम् पुष्टिवर्धनम् रूपाणि बिभ्रतम् पृथक् पुष्टिमिन्द्रम् वयोधसम् द्विपदम् छन्द इहेन्द्रियम् उक्षाणङ्गान्नवयोदधत् वेत्वाज्यस्य होतर्यज होतायक्षच्छतक्रतुम् हिरण्यपर्णमुक्थिनम् रशनाम् बिभ्रतम् वशिम् भगमिन्द्रम् वयोधसम् ककुभम् छन्द इहेन्द्रियम् वशाम् देहगङ्गान्नवयोदधत् वेत्वाज्यस्य होतर्यज होतायक्षत्स्वाहाकृतेः अग्निम् गृहपतिम् पृथक् वरुणम् भेषजम् कविम् क्षत्रमिन्द्रम् वयोधसम् अतिच्छन्दसञ्छन्द इन्द्रियम् बृहदृषभङ्गाम् वयोदधत् वेत्वाज्यस्य होतर्यज समिद्धो अग्निः समिधा सुषमिद्धो वरेण्यः गायत्री छन्द इन्द्रियम् क्रियविर्गोर्वयोदधुः तनूनपाच्छुचिव्रतः तनूपाच्च सरस्वती उष्णिच्छन्द इन्द्रियम् नित्यवाड्गौर्वयोदधुः यदाभिरग्निरेड्यः सोमो देवो अमर्त्यः अनुष्टुच्छन्द इन्द्रियम् त्रिवत्सो गौर्वयोदधुः स्वर्हिरग्निः पूषण्वान् स्तीर्णबर्हिरमर्त्यः बृहते छन्द इन्द्रियम् पञ्चाभिर्गौर्वयोदधुः दुरो देवीर्दिशो महीः ब्रह्मा देवो बृहस्पतिः पङ्क्तिश्छन्द इहेन्द्रियम् तुर्यवाड्गौर्वयोदधुः कुशे जह्वी सुपेशसा विश्वे देवा अमर्त्याः त्रिष्टुच्छन्द इन्द्रियम् पृष्ठवाग्गौर्वयोदधुः दैव्या होदाराभिषजा इन्द्रेण सयुजा युजा जगति छन्द इहेन्द्रियम् अनड्वान्गौर्वयोदधुः तिस्र इडा सरस्वती भारते मरुतो विशः विराच्छन्द इहेन्द्रियम् धेनुर्गौर्नवयोदधुः त्वष्टातुरीपो अद्भुतः इन्द्राग्निपुष्टिवर्धना द्विपाच्छन्द इहेन्द्रियम् उक्षागौर्नवयोदधुः समिता नो वनस्पतिः समिता प्रसुवन्भगम् ककुच्छन्द इहेन्द्रियम् वशादेहगौर्नवयोदधुः स्वाहायज्ञम् वरुणः सुक्षत्रो भेषजम् करत् अतिच्छन्दाश्छन्द इन्द्रियम् बृहदृषभो गौर्वयोदधुः वसन्ते नर्तुना देवाः वसवस्त्रिवृतास्तुतम् रथन्तरेण तेजसा हविरिन्द्रे वयोदधुः ग्रीष्मेण देवा ऋतुना रुद्राः पञ्चदशे स्तुतम् बृहदायशसाबलम् हविरिन्द्रे वयोदधुः वर्षाभिरुतुरादित्याः स्तोमे सप्तदशे स्तुतम् वैरूपेण विशोचसा हविरिन्द्रे वयोदधुः शारदेनर्तुना देवाः एकविपुंसर्भवस्तुतम् वैराजेन श्रियाश्रियम् हविरिन्द्रे वयोदधुः हेमन्तेनर्तुना देवाः मरुतस्त्रिणवे स्तुतम् बलेन शक्वरेः सह हविरिन्द्रे वयोदधुः शैशिरे नर्तुना देवाः त्रयस्त्रिपुंसे मृगग्रस्तुतम् सत्येन रेवतीः क्षत्रम् हविरिन्द्रे वयोदधुः देवम् बर्हिरिन्द्रम् वयोधसम् देवम् देवमवर्धयत् गायत्र्या छन्दसेन्द्रियम् तेज इन्द्रे वयोदधत्
वसुवने वसुधेयस्य वेतु यज देवीर्द्वारो देवमिन्द्रम् वयोधसम् देवीर्देवमवर्धयन् उष्णिहा छन्दसेन्द्रियम् प्राणमिन्द्रेव यो दधत् वसुवने वसुधेयस्य वियन्तु यज देवी देवम् वयोधसम् उषे इन्द्रमवर्धताम् अनुष्टुभा छन्दसेन्द्रियम् वाचमिन्द्रेव यो दधत् वसुवने वसुधेयस्य वीतान्यज देवी जोष्टी देवमिन्द्रम् वयोधसम् देवी देवमवर्धताम् बृहत्या छन्दसेन्द्रियम् श्रोत्रमिन्द्रेव यो दधत् वसुवने वसुधेयस्य वीतान्यज देवी ऊर्जाहुति देवमिन्द्रम् वयोधसम् देवी देवमवर्धताम् पङ्क्त्या छन्दसेन्द्रियम् शुक्रमिन्द्रेव यो दधत् वसुवने वसुधेयस्य वीताङ्गज देवादेव्याहोतारा देवमिन्द्रम् वयोधसम् देवादेवमवर्धताम् त्रिष्टुभा छन्दसेन्द्रियम् त्रिषिमिन्द्रेव यो दधत् वसुवने वसुधेयस्य वीताङ्गज देवीस्तिस्रस्तिस्रो देवीर्वयोधसम् पतिमिन्द्रमवर्धयन् जगत्या छन्दसेन्द्रियम् बलमिन्द्रेव यो दधत् वसुवने वसुधेयस्य भियन्तु यज देवो नराशगुंसो देवमिन्द्रम् वयोधसम् देवो देवमवर्धयत् विराजा छन्दसेन्द्रियम् रेत इन्द्रेव यो दधत् वसुवने वसुधेयस्य वेतु यज देवो वनस्पतिर्देवमिन्द्रम् वयोधसम् देवो देवमवर्धयत् द्विपदा छन्दसेन्द्रियम् भगमिन्द्रेव यो दधत् वसुवने वसुधेयस्य वेतु यज देवम् बर्हिर्वारुकीनाम् देवमिन्द्रम् वयोधसम् देवम् देवमवर्धयत् ककुभा छन्दसेन्द्रियम् यश इन्द्रेव यो दधत् वसुवने वसुधेयस्य वेतु यज देवो अग्निस्पृष्टकृद्देवमिन्द्रम् वयोधसम् देवो देवमवर्धयत् अतिच्छन्दसा छन्दसेन्द्रियम् क्षत्रमिन्द्रेव यो दधत् वसुवने वसुधेयस्य वेतु यज